श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम्। अथ श्री प्रत्यंगिरा कवचम्। ओम देवदेव महादेव सर्वज्ञ करुणानिधे प्रत्यंगिरायाः कवचं सर्वरक्षाकरं नृणां जगन्माङ्गलिकं नाम प्रसिद्धं भुवनत्रये सर्वरक्षाकरं नृणां रहस्यमपि तद्वद। श्री शिव उवाच शृणु कल्याणि वक्ष्यामि कवचं शत्रुनिग्रहं परप्रेषितकर्माणि तत्र शल्यातिभक्षणं महाभिचारशमनं सर्वकार्यप्रदं नृणां परसेनासमूहे च राज्ञमुद्दिश्य मण्डलात् जपमात्रेण देवेसि सम्यगुच्चाटनं भवेत् सर्वतन्त्रप्रशमनं कारागृहविमोचनं क्षयापस्मारकुष्ठादि तापज्वरनिवारणं पुत्रदं धनदं श्रीदं पुण्यदं पापनाशनं वस्यप्रदं महाराज्ञं विशेषाच्छत्रुनाशनं सर्वरक्षापरं शून्य ग्रहपीडाविनाशनं बिन्दुत्रिकोणं त्वथ पञ्चकोणं दलाष्टकं षोडशपत्रवृत्तं महीपुराणे वृतमम्बुजाक्षि लिखेन्मनोरञ्जनमग्रतोऽपि यां यां पुरीं याति रिपुः प्रयोगात् स्वतं निवृत्त्या रघुनाथबीजात् महीपुरात् पूर्वमेव द्वात्रिंशत्पत्रमालिखेत् अन्तरे भूपुरं लेख्यं कोणाग्रे क्षां समालिखेत् भद्रकालीमनुं लेख्यं मन्त्रं प्रत्यङ्गिरात्मकं भद्रकालियुक्तमार्गेण पूज्यां प्रत्यङ्गिरां शिवां रक्तपुष्पैः समभ्यर्च्य कवचं जपमाचरेत् सकृत्पठनमात्रेण सर्वशत्रून् विनाशयेत् शत्रवश्च पलायन्ते तस्य दर्शनमात्रतः मासमात्रं जपेद्देवी सर्वशत्रून् विनाशयेत् यां कल्पयन्ती प्रदिशं रक्षेत् काली त्वधर्मणि रक्षेत् करालत्वाग्नेयां सदा मां सिंहवाहनी यां यां दिशं सदा रक्षेत् तृक्षज्वालास्वरूपिणी नैऋत्यां रक्षतु सदा मास्मान् रुच्छो अनागसः वारुण्यां रक्षतु मम प्रजां च पुरुषार्थिनी वायव्यां रक्षतु सदा यातु धान्यो ममाखिलाः दंष्ट्राकरालवदना कौबेर्यां बडबानला ईशान्यां मे सदा रक्षद्वीरांश्चान्यानि बर्हय उग्रा रक्षेदधो भागे मायामन्त्रस्वरूपिणी ऊर्ध्वं कपालिनी रक्षेत् क्षं ह्रीं हुं फट् स्वरूपिणी अथो मे विदिशं रक्षेत् कुरुकुल्ला कपालिनी प्रविचित्ता सदा रक्षेत् दिवारात्रं विरोधिनी कुरुकुल्ला तु मे पुत्रान् बान्धवानुग्ररूपिणी प्रभादीप्तग्रहा रक्षेत् माता पुत्रां स्वमातृजान् स्वभृत्यान् मे सदा रक्षेत् पायात् सा मे पशून् सदा अजिता मे सदा रक्षेदपराजितकामदा केशं रक्षेत् सह प्राणी द्विनेत्रा कासरात्रिका फालं पातु महाक्रूरा वेगकेशी शिरोरुहान् भ्रुवा मे क्रूरवदना पायाश्चण्डी प्रचण्डिका श्रोत्रयोर्युगलं पातु तदा मे शङ्खकुण्डला प्रेतचित्यासना देवी पायान्नेत्रयुगं मम मम नासायुगद्वन्द्वं ब्रह्मरोच्चिष्ट्यमित्रः कपोलौ मे सदा पातु भृगवश्चापि सेधिरे ऊर्वोष्ठं तु सदा पातु रथस्केव विभुर्दिया अधरोष्ठं सदा पातु अज्ञातस्ते वसो जनः दन्तपङ्क्तिद्वयं पातु ब्रह्मरूपी करालिनी
वाचं वागीश्वरी रक्षेत्रसनां जननी मम चुबुकं पातु मेन्द्राणि तनूं रुच्छस्व हेलिका कर्णस्थानं मम सदा रक्षतां कम्बुकन्धरा कण्ठध्वनिं सदा पातु नादब्रह्ममयी मम जठरं मेऽङ्गिरः पुत्री मे वक्षः पातु काञ्चनी पातु मे भुजयोर्मूलं जातवेदस्वरूपिणी दक्षिणं मे भुजं पातु सततं कालरात्रिका वामं भुजं वामकेसि परायन्ती परावती पातु मे कूर्परद्वन्द्वं मनस्तत्त्वाभिधासति वाचं वागीश्वरी रक्षेत्रसनां जननी मम वज्रेश्वरी सदा पातु प्रकोष्ठयुगलं मम मणिद्वयं सदा पातु धूम्रा शत्रुजिघांसया पायात्करतलद्वन्द्वं कदम्बवनवासिनी वामपाण्यङ्गुली पातु हिनस्ति परशासनम् सव्यपाण्यङ्गुली पातु यदवैशी चतुष्पदी नाभिं नित्या सदा पातु ज्वाला भैरवरूपिणी पञ्चास्य पीठनिलया पातु मे पार्श्वयोर्युगं पृष्ठं प्रज्ञेश्वरी पातु कटिं स्वस्थनितम्बिनी गुह्यमानन्दरूपा व्यादण्डं ब्रह्माण्डनायकी पायान्मम गुदस्थाना बिन्दुमौलिमनःशुभा बीजं मम सदा पातु दुर्गा दुर्गार्तिहारिणी ऊरु मे पातु क्षान्तात्मा त्वं प्रत्यस्य स्वमृत्यवे वाणी दुर्गा सदा पातु जानुनी वनवासिनी जङ्घाकाण्डद्वयं पातु यश्च जामी सपातिनः गुल्भयोर्युगलं पातु योऽस्मान् द्वेष्टि वधस्वतं पदद्वन्द्वं सदा व्यान्मे पदाविस्फार्य तच्छिरः अभिप्रेहि सहस्राक्षा पादयोर्युगलं मम पायान्मम पदद्वन्द्वं दहनग्निरिवप्रदं सर्वाङ्गं पातु पानेयात् सर्वप्रकृतिरूपिणी मन्त्रं प्रत्यङ्गिराकृत्या कृत्याच्छा सुहृदो सुहा पराभिचारकृत्यात्मा समिधं जातवेदसं परप्रेषितशल्यात्मे तमितो नाशयामसि वृक्षादिप्रतिरूपात्मा शिवं दक्षिणतस्कृधि अभयं सततं पश्चात् भद्रमुत्तरतो गृहे भूतप्रेत पिशाचाद्यानु प्रेषितानु जहिमां प्रति भूतप्रेतपिशाचादि परतन्त्रविनाशिनी पराभिचारशमनी धारणात् सर्वसिद्धिदां भूर्जपत्रे स्वर्णपत्रे लिखित्वा धारयेत्यदि सर्वसिद्धिमवाप्नोति सर्वत्र विजयी भवेत् एकवृत्तिं जपेद्देवी सर्वऋक्जपदा भवेत् भद्रकाली प्रसन्ना भूतभीष्टफलदा भवेत् बन्दीगृहे सप्तरात्रं चौरित्रव्यष्टरात्रकं महाज्वरे सप्तरात्रम् उच्चाते मासमात्रकं महाव्याधिनिवृत्तस्यान्मण्डलं जपमाचरेत् पुत्रकार्ये मासमात्रं महाशत्रुत्वमण्डलात् युद्धकार्ये मण्डलं स्याधार्यं सर्वेषु कर्मसु अस्मिन् यज्ञे समाहव्या रक्तपुष्पैः समर्चयेत् नत्वा न कर्तुमर्हासि इषुरूपे गृहात् सदा शास्त्रालये चतुष्पथे स्वगृहे गेहलीस्थले निखनेत्यं त्रिशल्यादि तदर्थं प्रापयासु मे मासोचिष्ठश्च द्विपदमेतत्किञ्चिश्चतुष्पदं मज्जातिरनुजानस्यान् मासावेसि प्रवेशिनः बले स्वप्नस्थले रक्षेद्यो मे पापं चिकीर्षति आपादमस्तकं रक्षेत्तमेव प्रतिधावतु प्रतिसर प्रतिधाव कुमारीव पितृगृहं मूर्धानमेषां स्फोटय वधां येषां कुले जहि ये मे मनसा वाचा यश्च पापं चिकीर्षति तत्सर्वं रक्षतां देवी जहि शत्रुं सदा मम खट्पर्जहि महाकृत्ये
विधूमाग्निसमप्रभे देवी देवी महादेवी मम शत्रून् विनाशय त्रिकालं रक्ष मां देवी पठतां पापनाशनं सर्वशत्रुक्षयकरं सर्वव्याधिविनाशनम् इदं तु कवचं ज्ञात्वा जपेत् प्रत्यङ्गिरारुचं शतलक्षं प्रजप्त्वापि तस्य विद्या न सिद्ध्यति मन्त्रस्वरूपकवचमेककालं पठेत्यदि भद्रकाली प्रसन्नात्मा सर्वाभीष्टं ददाति हि महापन्नो महारोगी महाग्रद्यादिपीडने कवचं प्रथमं जप्त्वा पश्चादृक्जपमाचरेत् पक्षमात्रात् सर्वरोगा नश्यन्त्येव हि निश्चयं महाधनप्रदं पुंसां महादुःस्वप्ननाशनं सर्वमङ्गलदं नित्य वाञ्छितार्थफलप्रदं कृत्यादिप्रेषिते ग्रस्ते पुरस्ताप्जुहुयाद्यदि प्रेषितं प्राप्य झडति विनाशं प्रददाति हि स्वगृह्योक्तविधानेन प्रतिष्ठाप्य हुतासनं त्रिकोणकुण्डे चावाह्य षोडशैरुपचारतः यो मे करोति मन्त्रोण खट्पज्जहिति मन्त्रतः हुने दयुतमात्रेण यन्त्रस्य पुरुतो द्विजः क्षणादावेशमाप्नोति भूतग्रस्तकलेबरे विभीतकमपामार्गं विषवृक्षसमुद्भवं गुलीचीं विकतं कान्तमं कोलं निम्बवृक्षकं त्रिकटुं सर्षपं शीघ्रं लशुनं भ्रामकं फलं पञ्चरुचिषु सम्पाद्य आचार्य सहितः शुचिः दिनमेकसहस्रं तु हुनेत्यानपुरःसरः सर्वारिष्टः सर्वशान्तिः भविष्यति न संशयः शत्रुकृत्ये चैवमेव हुनेत्यदि समाहितः सशत्रुर्मित्रपुत्रादियुक्तो यमपुरीं व्रजेत् ब्रह्मापि रक्षितुं नैव शक्तः प्रतिनिवर्तने महात्कार्यसमायोगे एवमेवं समाचरेत् तत्कार्यं सफलं प्राप्य वाञ्छितान् लभते सुधीः इदं रहस्यं देवेसि मन्त्रयुक्तं तवानघे शिष्याय भक्तियुक्ताय वक्तव्यं नान्यमेव हि निकुम्भिलामिन्द्रजिता कृतं जयरिपुक्षये इति श्रीमहालक्ष्मीस्ते प्रत्यक्षसिद्धिप्रदे उमामहेश्वरसंवादे श्रीशङ्करेण विरचिते श्रीप्रत्यङ्गिराकवचं सम्पूर्णं सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ओं नमः शिवाय।